Shri Sai
उपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम् प्रणो देवी सरस्वती वाजेभिर्मादिनीवती धीनामवित्रवतु गणेशाय नमः सरस्वत्यै नमः श्रीगुरुभ्यो नमः हरिः ॐ गणानां त्वा गणपतिं हवामहे गणपतिमिति गणपतिं हवामहे कविं उपमश्रवस्तममित्युपमश्रवः तमम् ज्येष्ठराजं ज्येष्ठराजमिति ज्येष्ठराजं ब्रह्मणः ब्रह्मणस्पते न शृण्वन्नोतिभिः सीदा ओतिभिर्ज्योतिभिः सीदसादनम् सादनमिति सादनम् प्रणः नो देवी सरस्वती वाजेभिर्वाजिनीवती वाजिनीवतीति वाजिनीवती धीनामवित्री अवित्र्यवतु अवद्वित्यवतु ॐ शान्तिः श्री साईश्वराय नमः हरिः ॐ हृदाकाशे सदा भान्तं शान्तमानन्दरूपिणं ज्ञानभानुमहं वन्दे सद्गुरुं सत्यसायिनम् ॐ श्री साई दत्तात्रेयाय नमः ॐ श्री साई वरदः कार्तवीर्यादिराजराज्यप्रदः अनघः विश्वश्लाघ्यः अमिताचारः दत्तात्रेयमुनीश्वरः पराशक्तिपदासृष्टः योगानन्दः सदोन्मदः समस्तवैरितेजोहृत् परमामृतसागरः अनसूयागर्भरत्नं भोगमोक्षसुखप्रदः दत्तात्रेय हरे कृष्ण उन्मत्तानन्ददायक दिगम्बर मुने बाला पिशाचज्ञानसागर ॐ ग्राम श्री साई राम रक्ष माम् ॐ ग्राम श्री साई राम पाहि माम् हे परमेश्वर दीनदयालो साईनाथ गुरुदेव कृपालो रक्ष रक्ष जगदीश्वर साई आर्तत्राणपरायण साई समर्थ सद्गुरु साईनाथ महाराज
गुरवे श्री सत्यसाईनाथ श्री पादुकां पूजयामि नमः। ॐ श्रीं ह्रीं क्लीं ॐ श्री परमगुरवे श्री शिरडी साईनाथ श्री पादुकां पूजयामि नमः। ॐ श्रीं ह्रीं क्लीं ॐ श्री परमेष्ठि गुरवे श्री दत्तात्रेय स्वामी श्री पादुकां पूजयामि नमः। सद्गुरु चरणारविन्दाभ्यां नमः। ॐ नमो गुरुभ्यो गुरुपादुकाभ्यो नमः परेभ्यः परपादुकाभ्यः आचार्य सिद्धेश्वर पादुकाभ्यो नमो अस्तु पट्टिपति पादुकाभ्यः। ॐ शान्ति शान्ति शान्तिः। श्री साईश्वराय नमः। हरिः ॐ। ॐ यो वां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति। चन्द्रमा वा अवां पुष्पम् पुष्पवान् प्रजावान् पशुमान् भवति। य एवं वेद योपामायतनं वेद आयतनवान् भवति। अग्निर्वा अपामायतनम् आयतनवान् भवति। यो अग्निरायतनं वेद आयतनवान् भवति। आपो वा अग्निरायतनम् आयतनवान् भवति। य एवं वेद योपामायतनं वेद आयतनवान् भवति। वायुर्वा अवामायतनम् आयतनवान् भवति। यो वायोरायतनं वेद आयतनवान् भवति। आपो वै वायोरायतनम् आयतनवान् भवति। य एवं वेद योपामायतनं वेद आयतनवान् भवति। असौ वै तपन्नपामायतनम् आयतनवान् भवति। यो मुष्यतपत आयतनं वेद आयतनवान् भवति। आपो वा अमुष्यतपत आयतनम् आयतनवान् भवति। य एवं वेद योपामायतनं वेद आयतनवान् भवति। चन्द्रमा वा अवामायतनम् आयतनवान् भवति। यश्चन्द्रमस आयतनं वेद आयतनवान् भवति। आपो वै चन्द्रमस आयतनम् आयतनवान् भवति। य एवं वेद योपामायतनं वेद आयतनवान् भवति। नक्षत्राणि वा अपामायतनम् आयतनवान् भवति। यो नक्षत्राणामायतनं वेद आयतनवान् भवति। आपो वै नक्षत्राणामायतनम् आयतनवान् भवति। य एवं वेद योपामायतनं वेद आयतनवान् भवति। पर्जन्यो वा अवामायतनम् आयतनवान् भवति। यः पर्जन्यस्यायतनं वेद आयतनवान् भवति। आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति। य एवं
वेद यो मामायतनं वेद आयतनवान् भवति संवत्सरो वा अपामायतनम् आयतनवान् भवति यः संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति य एवं वेद योऽप्सुनाभं प्रतिष्ठितां वेद प्रत्येव तिष्ठति ॐ राजाधिराजाय प्रसव्यसाहिने नमो वयं वैश्रवणाय कुर्महे समे कामान् कामकामाय मह्यम् कामेश्वरो वैश्रवणो ददातु कुबेराय वैश्रवणाय महाराजाय नमः ॐ शान्ति शान्ति शान्तिः Our Father, who art in heaven, hallowed be thy name. Thy kingdom come, thy will be done on earth as it is in heaven. Give us this day our daily bread, and forgive us for our trespasses, as we forgive those who trespass against us. And lead us not into temptation, but deliver us from evil. For thine is the kingdom, and the power, and the glory, forever and ever. Amen. Shema Israel, Adonai Eloheinu, Adonai Echad, Adonai Echad, Adonai Echad, Hashem Baruch Vayishtem Asti, Ushta Asti, Ushta Ahroy, Yatashai, Vayishtai Hashem, Namo Tassa, Bhagavato, Arahato, Samma, Sambuddhassa, Namo Tassa, Bhagavato, Arahato, Samma, Sambuddhassa, Namo Tassa, Bhagavato, Arahato, Samma, Sambuddhassa, Buddham Sharanam Gacchami, Dhammam Sharanam Gacchami, Sangham Sharanam Gacchami. Bismillahirrahmanirrahim. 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 La ilaha illallah, Allah, Allah. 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 Om Saishwaraya Vidmahe Satyadevaaya Dhimahi Tanna Sarva Prachodayat. Om Bhaskaraya Vidmahe Sai Devaya Dhimahi Tanna Surya Prachodayat. Om Prematmanaya Vidmahe Hiranyagarbhaya Dhimahi
Krishna